श्री दुर्गा त्रिजगन्माता श्रीमत्कैलासवासिनी। हिमाचल गुहाकान्तमाणिक्यमणिमण्डपा। गिरिदुर्गा गौरहस्ता गणनाथ वृताङ्गणा। कल्पकारण्य संवीत मालती कुञ्जमन्दिरा। धर्मसिंहासनारूढा डाकिन्यादि समाश्रिता। शुद्ध विद्याधरा मत्स्यवधूटी निकरस्तुता। चिन्तामणिशिलाक्लृप्त द्वारावळि गृहान्तरा। कटाक्ष वीक्षणापेक्ष कमलाक्षि सुराङ्गना। लीला भाषण संलोल कमलासन वल्लभा। यामळोपनिषन्मन्त्र विलपच्छुक पुङ्गवा। दूर्वादल श्यामरूपा दुर्वारमदविह्वला। नवकोरक सम्पच्छ्री कल्पकारण्यकुन्तला। वेणी कैतक बर्हांशु विजित स्मर पट्टसा। कच सीमन्त रेखान्त लम्ब माणिक्यलम्बिका। पुष्पबाण शरालीढ घनधम्मिल्लभूषणा। फालचन्द्रकलाप्रान्त सत्सुधा बिन्दुमौक्तिका। चूली कन्दर्पध्वजताकीर्ण मकराङ्कित कुण्डला। कर्णरत्नौघ चिन्तार्क कमनीय मुखाम्बुजा। कारुण्यस्यन्दिवदना गण्डमूल सुकुङ्कुमा। ओष्ठबिम्ब फलामोद शुकतुण्डाभनासिका। तिलचम्पक पुष्पश्री नासिकाभरणोज्ज्वला। नासा चम्पक संस्रस्त मधुबिन्दुकमौक्तिका। मुख पङ्कज किञ्जल्क मुक्ता जालसुनासिका। साळुवेष मुखास्वाद लोलुपाधर पल्लवा। रदनांशु नटी रङ्ग प्रस्तावन पटाधरा। दन्तलक्ष्मी गृहद्वार नीहारांश्वधरच्छदा। विद्रुमाधर बालार्क मिश्र स्मेरांशु कौमुदी। मन्त्रबीजाङ्कुराकार द्विजावळि विराजिता। सल्लापलक्ष्मी माङ्गल्य मौक्तिकस्रग्रदालया। ताम्बूलसार सौगन्धि सकलाम्नाय तालुका। कर्णलक्ष्मी विलासार्थ मणिदर्पण गण्डभूः। कपोलमुकुटाक्रान्त कर्णताटङ्क दीधितिः। मुखपद्मरजस्थूल हरिद्राचूर्णमण्डिता। गण्डादर्श।